জীবনে আনন্দ, সুখ, শান্তি, জীবনের কর্মক্ষেত্রে সাফল্য, সুসংবাদ এবং মনের গোপন ইচ্ছা পূর্ণ করতে একবার শুনুন এই শক্তিশালী হনুমান মন্ত্র। যে মন্ত্রের মাধ্যমে হনুমানজির প্রশংসা করা হয়েছে এবং হনুমানজির গুণগান করা হয়েছে, ফলে হনুমানজি অত্যন্ত প্রসন্ন হয়ে থাকেন। তাই সবাই নিজের নিজের মনের ইচ্ছা হনুমানজিকে জানিয়ে ভক্তিভরে শ্রবণ করুন এই পবিত্র হনুমান মন্ত্র এবং অবশ্যই কমেন্ট বক্সে লিখে যাবেন জয় সীতারাম, জয় হনুমান। কারণ হনুমানজি শ্রী রামের নামে অত্যন্ত প্রসন্ন হন। যেখানে শ্রীরামের নাম নেওয়া হয় সেখানে হনুমানজি থাকেন। তাই কমেন্ট বক্সে লিখে যাবেন জয় সীতারাম, জয় হনুমান এবং নতুনরা সাবস্ক্রাইব, লাইক এবং শেয়ার করে দেবেন এবং হাই পয়েন্ট অবশ্যই দিয়ে যাবেন। বলুন জয় সীতারাম, জয় হনুমান। अतुलितवलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलावदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं
शकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं शकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं
वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं दनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं
शकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं
वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं
सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि
अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेयं धनुजवं कृशनं ज्ञानिनानम् अग्रगण्यं सकलगुणनिधानं वानराणाम् अधीशं रघुपतिप्रियभक्तं वातजातं नमामि।